वक्रतुण्डमकाय निर्विघ्नं कुरु मे देव सर्वकार्येषु संवदा ॐ श्रीमहागणाधिपतये नमः ॐ विश्वक्सेनाय नमः ॐ श्रीराम राम रामे रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् रामनाम वरानने वर्णमाला स्तोत्रमु भूर्भुवस्तु वः नमो भूपतये, नमो भगवते दशावतारस्वरूपाय श्रीमहाविष्णवे अनन्तरूपाय वेदनारायणाय वेदरक्षकाय मत्स्यकमलोचनाय इच्छामीनाय मत्स्यावताराय सनातनाय मेरुमन्दर नित्यप्रबुद्धाय विहारकच्छपाय क्षीरसागर मथनहेतवे विश्वाक्षाय विश्वम्भराय हिरण्याख्यवधाय निष्कम्प नित्यपरमपदस्थिताय भूम्युद्धारकाय विश्वपवित्रीकृतब्रह्मानन्दाय श्वेतवराहाय श्रीभूलक्ष्मीसमेत शङ्खचक्र गदा वरदा अभय चतुर्हस्ताय पूर्णरूपाय श्रीमुष्णेशाय स्वयंभुवे सालग्रामनिवासाय अच्युतानन्दगोविन्दाय अनन्तकाल पुण्यलोकफलप्रदाय द्वादीति प्रियाय प्रत्यूष कालाभ्य सूंदर काक्षा प्रदोष निशीधि काल प्रियाय प्रिया सिद्धिदा सकल ऐश्वर्य प्रदाय महाकोलाय वक्रदंष्ट्राय स्रुवतुण्डाय महाबलाय वेदगर्भाय श्री आदिवराहाय श्रीमुष्णक्षेत्रनित्यपुष्करिणीतीर्थरूपाय हव्यदेहाय यज्ञवराहाय सग्मज्ञाय दक्षिणमुखाय वेदनीत्रामय सहस्राक्षाय ऋषिकेशाय मम सकलग्रह भूत प्रेत पिशाच बेताल यक्ष गंधर्व राक्षसग्रह विषयन्तु भय पीड़ा निवारणाय निवारणाय मम सकल ऋण रोग दारिद्र्य अधिकार भय राज्य भ्रंश भय प्रभु संबंध भय निवारणाय मम सकल धन राज्य भू लाभ प्राप्ति करणाय मम परहस्तगत धन भू राज्य स्वहस्तगत प्राप्ति करनाय मम अपूर्व राज्य वैभव सिद्धिदाय सकल भूमंडलाधिपत्य प्रदाय अनंत पद्मनाभाय मम वंशाभिवृद्धिकरणाय शम्भीमाया आवहित माम् धातरक्षकाय दैह्यहन्ताय इन्द्ररक्षकाय शङ्खचक्रगदाधराय महावराः ज्ञानमूर्तये जगत कारणाय सत्य संकल्पाय सत्येश्वराय कर्म साक्षिणे जगत कल्याणाय कालातीताय का विश्वाय तनाय स्तंभोद्भवाय दिव्य नृशुंभाय प्रह्लाद भरद जय जय श्रीबराह्म लक्ष्मीन्द्र शृङ्हाय सन्वदेव दीक्षोभनकराय सर्वदेव नमसृताय सन्ध्याकाल यादृक्ष हरे कालेन्द्र शृङ्हाय श्रीभूदेवी पुत्र नरकानुग्रहसिद्धिदाय गोवर्धनगिरिधारिणे लीलामानुषविग्रहाय क्रीडा वल्लभाय कलियुग भूवैकुण्ठ क्रीडाद्रि श्रीवेङ्कटाचलक्षेत्रनिवासाय अर्चावतार श्रीदेवी गोदेवी समेत श्री श्रीनिवासगोविन्दाय गरुडवाहनाय श्रीभूवराहाय परम पुरुषाय पुरुषोत्तमाय शेष सिंहासनाय शन वासुदेवाय अन शेषाने लयोदक विहारा विश्व दिव्य मंगल विग्रहाय सन्व मंगलराय भगवते हूं पतञ्जे सुबक भोक भोरं सी लक्ष्मी पुरुषोत्तम परब्रह्माने हूं फट स्वाहा सर्वमङ्गल मङ्गल्ये शिवे सर्वार्धसादिगे शरण्ये त्रयम्बिगे अन्त लक्ष्मी देवी नारायणि नमोऽस्तुते दे। मङ्गलम् भगवान् विष्णुः मङ्गलम् अधोधन मङ्गलम् पुण्डलीकाक्ष मङ्गलं गरुडध्वजा मङ्गलम् अनन्तपद्मनाभाय मङ्गलाय धनूहरिः वासुदेवाय मङ्गलं विश्वरूपिणे मङ्गलं श्रीलक्ष्मीनाथाय जगन्नाथाय मङ्गलम् जगन्नाथाय मङ्गलम् जगन्नाथाय मङ्गलम् श्रियत्कान्ताय कल्याणनिधये नितजेष्ठिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् ॐ स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्यायेन वाद्येन महिम् महिषाः गोब्राह्मणेभ्यः शुभवस्तु नित्यम् लोकाः समस्ता सुखिनो भवन्तु सुखिनो भवन्तु सुखिनो भवन्तु ॐ स्वस्ति ॐ स्वस्ति ॐ स्वस्ति